स्वाधीन त्रिविध चेतना चेतन स्वरूप स्थिति प्रवृत्ति भेदम् क्लेश कर्माद्यशेष दोषा संस्पृष्टम् स्वाभाविकानवधिकार्य शक्ति तेजः सौशील्य वात्सल्यमार्दवार्जव सौहार्द साम्य कारुण्य माधुर्य गाम्भीर्य औदार्य चातुर्य स्थैर्य धैर्य शौर्य पराक्रम सत्यकाम सत्यसङ्कल्प कृतित्व कृतज्ञताद्य सङ्ख्येय कल्याण गुणगणौघ महार्णवम्।